श्री सच्चिदानंद सदगुर साईनाथ महाराज के जय ओम अश्व सुहा मृष्ण धूप धूपयामी देव ये बृथमिया म घातवा मघस दवा शीर्षे मघाए दवा म गस शीर्षे दीपम् नर्शयामि ॐ चन्द्र मामनसो जादश्चक्षोः सूरजोऽजायत श्रोत्राद्वायुश्च परानश्च मोघादग्निरजायत दीपम् नर्शयामि अद महानेवेद्यम् निवेदयामि ॐ प्रजापदे तपदे्यन्यो विषवारूपानि परिदा बभूव जतकामास्ते जुहुमस्तन्नो अस्तु वय कुश्याम बदयो अन्नपूर्णे सदा पूर्णे शङ्कर ज्ञानवैराग्यसिद्धि देहि च पार्वती माता च पार्वती देवी पिता देवो महेश्वरा बान्धवा शिवभक्ता च स्वदेशे भुवनत्रय चतुरस्त्रमण्डलम् कृतवान् तदुपरि नैवेद्यपातम् निधायेद गायत्रीमन्त्रेण पात्रान् सम्प्रोक्षयेद सत्यम् व्रतेन प्रहि नैवेद्यम् निवेदयामि ॐ य समाह ॐ अपानाय समाह ॐ यानाय समाह ॐ उदानाय समाह ॐ समानाय समाह ॐ ब्रह्मणे नमः मध्ये पानीयम् समर्पयामि पुनर्नेवेद्यं निवेदयामि ॐ रानाय सवाह ॐ अपानाय समाह यानाय समाह उदानाय ॐ समानाय ॐ ब्रह्मणे नमः नैवेद्यं समर्पयामि हस्तप्रक्षालनं समर्पयामिय मुखप्रक्षालनं समर्पयामिय सद्गुरो साईनाथ देवताभ्यो नमः प्रार्थनापूर्व नमस्कारं करोमि मध्यान आरती शुरू होता है सर्वानी एक स्वर आरती मनावी अब मध्यान आरती शुरू हो रही है आप सब एक सुर में आरती गाइए श्री सचिदानंद जय। पञ्चारु बाबे आरती आरती भूबे आरती गो माधव मु हार माधर माधव मुारु हार माधव अहं गम्भीर ध्यान अहं गम्भीर हि ध्यान कृष्णनाथा दन्तो चे तु दुता बाबा धनो चिता तु

वरु के राहि रंग भूमूझरनादली विदडोला श्रीरंग डोला श्रीरंग हारच साईबावा जयमनी जैसा बावा या तैसा भविषितया घना ऐसी माव माब माव आरती भाई बाबा तुम नाम मर जा தவ கவினாத்தாரணா

या दिवारि आरति सायिवाबा मादा गि धरव्य ग्रेवा चरण रजदेवा मा गणे क्रिया देवा दिदेवा

आरती साइबा चौथ दा दार दीवा कर दादी सावा निवा आरती साए बाबा जय देव जय देव अवधूताहु साये अवधूता करकवचरणे देवि नो माता जय देव जय देवा, देवा अवतरसि तु परमादि नास्ति कान्ना हितु विभजने ना विना लीला असंख्यरूपाणि ीरान्ते तु सङ्गलदिनरजनी जय देव दय देव दत्ता सा अवधूताोडुनि कर तव चरणे देवी तो माता जय देव दय देवायवदस्वरूपे देव, का दर्शनत्वादि भने सौजयनिर सुनिया तद वै तारा लविने भूपे जम ना मंद वाजे उद्धर ले भोमिर वंशे धन मुनि लोका तारियने जय देव जय देव रत्ता अवधूता काये अवधूता लोडुन कर तव जर दे देवी तो माता जय देव जय देवा वेदन तत्वे हिंदू यवनांचा काही नावाया से झाला पुनरपि देमाने तो हिंदू यवन आहे दाविजे हा जय देव जय देवदत्तावधूता तो देव, देव, साई अवधूता दौड़ कर तव चरणी देवी तो माता जय देव जय देव दीवा साई राधा पद पद भावे परमाया मोहित जन मोघन धनि भावे बत कृपय सकलांजे संकट निरसावे ये शिल तरिजे भद्र शकृजनाने गावे जय देव जय देव दत्ता अवधूता हुक्ताये अवधूता जोड़ भी करता चरने देवी तो माता जय देव जय देव श्री माधव धर्मपुरा

ंदीन चर नोया नाही नुने लंगि आनंद पूजन भावे वाही नाम तमेवितादेव तमेव मधुष सखात्मेवे विद्यानम शर्मा देवा गाहीन वाचा भरसी वा मुद्यापुर सकलपरसमय नारायणा सरमयाम अशुकं केशव रामना पुष्णाम वासुदेव हरे धूम माधव गोपिता बल्लभम जानक नायकमराभचंद्रम हरे राम, हरे राम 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 हरे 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 कृष्ण हरे कृजन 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 हरे हरे श्री हरेला द्रा हरि ओं यज्ञमय Deva Tha, Hare Om धर्माणि प्रथमान्यासन् हे अनागम्यै वान सचन्दयत्र पुर्वे काद्या सन्ति देवा ॐ राजाधिराजाय प्रसय साहिने नमो भयं मयि श्रवणाय मे काम कामकामाय मय्या कामेश्वरो वै श्रवणोदरातु कुबेराज वै श्रवणाय महाराजा जनवा ओ स्वस्ति रामराजम्बो जम् स्वराचम् वैरा जम् वार जम्माराद् जमाद्रिवध्यमयन समंद भर्याद् इस्या सार्व भॉपस् सार्वा विशान्दादाद्वर्याद् उधैवै समद्र भर्यन्दाद् लोको मिगीतो मरुतात् परवेष्टारौ मरुतस्याश्वरस्य काम प्रि विश्वे देवा सभा सदयति श्रीनारायण वासुदेवाय सचिदानन्द्र सद्गुरु साईनाथ महाराजी जय अनन्ता तुलासीरे स्त भावे अनन्ता तुलात्सि रे ने अनन्ता मुखाचा शि देशेष गाता नमस्कार साष्टाङ्गी साईनादा मदा वे मणि द्वादा नेत्य भावे पुरावे दरे भाति स्वभावे तारुवाय दाता नमस्कार साईनाथा सा वसे वसेदो सदा भजा संत लीला विषे आज्ञ लोका परि द्वोजनाला परि अन्तरि नमस्कार साष्टाङ्गी साय ना वरा सारका सारी भूत साय प्रे कराया नमस्कार श्री साय ना वे करसान अल्पान्य बाला अमाध नुम वो निगाला मुगे गाल प्रेमी खरा ग्रास नमस्कार साष्टांग श्री साई राधा सुराधिक जाता पदा वन कजाते समानत्व देते दयागा विचित्र थे पदनाम नमस्कार साष्टांग दसीदाई दाता तुज जापदा पाहता गोवानी सदा रंगलेजेश्वर रूपी मिलाले करीरास क्रीडा सवे कृष्ण नाथा नमस्कार साष्टांग श्री सायनाथा गुलामा तो मागने कन्यावे राजो तो दिल अत्यंत भावे अभी मोहिराजा तारिया था नमस्कार साष्टांग श्री साई दादाय सा वा सै दृ गम्बरा अक्षयरूप पर्वतारामहि सारा अनुसयात्र कुमार बाबा ये बाजे स्थान जपा प्रतिवश कोलापुर भिक्षु निरमल न दृङ्गा धनपासे विदरा वा रस ऐ साये मतदेवा मकरे न मरो सदा सुखारे देश नमो चे ऐसा

अक्षय गान्ते सदवि लक्ष् विवासकरे दिनरदे रक्षति सङ्कटवारुणि अयुसाये वा या परि ध्यान तुले गुरुराया दुश्चकरे रयनाय पुरणानन्द सुखेताया से हरिगुणगाया अक्षय रूपतारापकू दुविधारा अनुश्रया त्रिकुमार बाबाये सदा सूपं चिदानन्द गन्धम् जगत्समवस्थान संहारयितुम् समचेतया मानुसुन्दरशयन्तं नमामेश्वरं सद्गुरुं सा साहि रातं भवद् वां सविदभौ समार्द वीर्यं मनोवागति तं मुनिर्ध्यानगम्यं जगद्व्यापकमुनिर्मलं निर्गुणत्वा नमामेश्वरम् सत् गुरुम् सायनाथम् ममाम् भोदिमगना भेदानाम् जनानाम् स्वदाश्रितानाम् स्वभते प्रियाणाम् समुद्धारणार्थम् खलु सम्भवन्त नमामेश्वरम् सत् गुरुम् सायनाथम् सदानीम् वरोच्छस्य मोराधिवासात् उदास राव विनते तमप्य प्रियंत करो कल्परुक्जादिकम साधयंत नमाभिश्वरम सद्गुरुं सहायनात्म सदा कल्परुक्क्षास्य तस्य आदभूले भवदभाव बुधिया صبرयाद सेवा ऋणान् पूर्वतां बोत्ते मुत्ते प्रदन्तम् नमामेश्वरम् सद्गुरुम् सायनादम् अनेका श्रुता श्रुतातनेन विलासे समावेश्रुतेषा न प्रभावम् अहम् आवहेन प्रसन्नात्मभावम् नमामेश्वरम् सद्गुरुम् साय राम सताम् मे श्रमा सदा सज्जनैसौ स्तुतं सन्न मद्वे जनामोरं वार्तभर प्रदन्तम् नमामेश्वरं सद्गुरुं सायिनाथ अजनमाद्यमेकम् परब्रह्म सा चात् स्वयं सामवमरा ममेवावतीर्णम् भवत्तर्शनार्दम् पुरिता प्रभोहम् नमामीश्वरं स गुरुम् साहितम् श्री साईश कृपाणि निखिलनुनान् सर्वार्थसिद्ध प्रदा युष्मत्पादरज प्रभाव मतुलम् धाता विवर्ताक्षमः सर्वज्ञा शरणम् गृहाञ्जलि पुरा सम्प्राप्यतोऽस्मि प्रभो श्रीमत् साय परेशपाद ज्ञान ज्ञानच्छरणीयम् मम रूप साईपधर राघोत्तमम् भक्त कुमम् प्रभु मायूपदचित्त शुद्धे चिन्तयाम्यमहर्णिशम्मुदा शरत् सुधांशु प्रतिमं प्रकाश उपादपात्रम् नव सायि नाथ वदेय मादाब्ज समासदारा स्वच्छयाता मबपा करोतु उपासना देवतसाय नाथ तव ये रमयो बा शनीनाथ सुदस्व रवे मनोमे तव पादयोमे ब्रंग मगरन्त अनेक जनवार्जित पाप संशयोर् भवे धमगा सरोर दर्शनात् समस्व धनवान बलाध श्री सायिनाथजनना भृतबोधेत्तास्तदपादशेवनरता सतलञ्ज भर्या संसारजनियगतौ धवनेर्वदासे कैवल्यधाम परमम् समवाप्नुवन्ति स्तोत्रमे तत्पणे भवत्या यो नरस्तन्मना सदा सद्गुरु सायुनाथस्य भवे भवेध्रुवम् करचरण कृतम् वा कायजम् कर्मजम् वा वा वेदम वेदम वर्वेद क्षम स्व जै न श्री प्रभु साईनाथ श्री सचिद सदगुरु साईनाथ महाराज की जय श्री सजनानंद सदगुरु साईनाथ महाराज की जय